पराक्रमी महाराजः अस्ति एवमस्ति। तस्य एका पुत्री अस्ति, सा गुणवती सुन्दरी सर्वमस्ति। इदानीं तस्मिन् राज्ये तत्रत्य राजकुमारः इलैट्स् तेषां पुत्राः, सेनाधिपतिमहोदयस्य पुत्रः अथवा मुख्यमन्त्रिमहोदयस्य पुत्रः अथवा बैरन् ट्रम्प् वा तादृशजनाः ते सर्वे तया सह विवाहं कर्तुम् इच्छन्ति। कारणं किं? सा राजकुमारी बहु सुन्दरी अस्ति। ततोपि अधिकं महाराजस्य एका एव पुत्री। So महाराजः द्रोणी किकिंग द बकेट महाराजस्य मरणानन्तरं तस्य पुत्र्याः पतिः एव अग्रिमराजा। सुन्दरी अपि गेट् बाय वन गेट् वन फ्री। विवाहं करोति चेत् सिंहासनमपि प्राप्नोति। अतः सर्वे राजकुमाराः सर्वेषां सन्तोषः आगच्छति। अतः सर्वे सन्तोषं विवाहं कृत्वा आगच्छन्ति। परन्तु एषा राजकुमारी अतीव बुद्धिमती, अतीव सुन्दरी, बुद्धिमती अपि अस्ति। अतः सा वदति, डैड पिताश्री अहं विवाहं करोमि, विवाहं न करोमि इति नास्ति, विवाहं करोमि, परन्तु अहं सामान्यजनैः सह ऐन्स्टीन् वा तादृशजनैः सह विवाहं न करोमि, किञ्चित् ऐक्यू आवश्यकं, मया सह किञ्चित्। ओके अस्तु। अतः ते आगत्य पृच्छन्ति, राजकुमारः आगच्छन्ति। राजकुमार पृच्छति, किं पठितवान्? अहं स्टान्फोर्ड् विश्वविद्यालये पठितवान्। किं पठितवान्? अहं न्यूक्लियर् इञ्जिनियरिङ्ग् पठितवान्। न्यूक्लियर् इञ्जिनियरिङ्ग् वा? अस्तु, न्यूक्लियर् इञ्जिनियरिङ्ग् विषये सा किमपि पृच्छति। पुनः अपरः आगच्छति, सः अपरः आगच्छति, सापि अन्य ऐवी किं डाक्टर् कालेज् तः पठितवान्। किं पठितवान्? बाट्नी पठितवान्। बाट्नी विषये किमपि पृच्छति। एवमेव एकैक राजकुमाराः आगच्छन्ति। कार्यं राजकुमारी बहु बुद्धिमती अस्ति। एकैक प्रश्नं पृच्छति, ते उत्तरं न जानन्ति, ते सर्वे गच्छन्ति। ते सर्वे राजकुमाराः विवाहं कर्तुं न शक्नुवन्ति। महाराजा अतीव दुःखितः। कारणं किं? रूपवती पुत्री अस्ति, परन्तु बुद्धिमती अस्ति। अतः किं वा करोमि, सा विवाहं न करोति किल, विवाहं न महाराजस्य दुःखमस्ति। तदा एते सर्वे राजकुमारः अतीव कुपिताः, क्रुद्धाः। अरे वयं पुरुषः, सा बालिका, अस्माकम् अपेक्षया बुद्धिं, ते सर्वे MCPs सन्ति, अतः तेषाम् अतीव कोपः अस्ति। तस्य बालिकायाः विषये किमपि करणीयमस्ति। अतः एवमेव ते गच्छन्तः आसन्। अनन्तरं वने गच्छन्ति, वनं गच्छन्ति, वने गच्छन्ति। वने गमनसमये तत्र एकः वृक्षः, उन्नतवृक्षस्य शाखा अस्ति। वृक्षः अस्ति, वृक्षस्य शाखा अस्ति। शाखायाम् एकः उपविष्टवान्, तस्य हस्ते एकः परशुः अस्ति, परशुः कर्तयति। वृक्षः अस्ति, शाखा ब्राञ्च्, अत्र उपविश्य कृत्वा कर्तयति। तदा एते राजकुमारः चिन्तितवन्तः, एषः पुरुषः साधारणपुरुषः, मूर्खः, साधारणमूर्खः, परममूर्खः, एषः एव योग्यः। किमर्थं योग्यः? राजकुमार्या सह विवाहं कर्तुम् एषः एव योग्यः। राजकुमारः चिन्तितवन्तः, द्रष्टुम् एवमस्ति, सः द्रष्टुं बहु सुन्दरः अस्ति। अक्षय कुमार प्लस अमिताभ बच्चन प्लस क्रॉस उन्नतः अस्ति। आगतवान्, ते उक्तवन्तः, महापुरुषः भवान् पण्डितः अस्ति, भवान् कृपया राजसभाम् आगच्छतु, राजभवनम् आगच्छतु, महाराजः भवादृशं महापुरुषं द्रष्टुमिच्छति। आगच्छामि। अनन्तरं ते किं कुर्वन्ति? ते राजकुमारः तत् मेकप् सर्वं करोति, सर्वं कुण्डलं स्थापयन्ति, अन्ते किं शार्ट् स्थापयन्ति, गच्छन्ति।
अनन्तरं ते गच्छन्ति तत्र महाराजः सिंहासने उपविशति अनन्तरं तत्र अन्ये सर्वे VIP जनाः सन्ति ते सर्वे गच्छन्ति अनन्तरं ते वदन्ति महाराज एषः समीपराज्यस्य पण्डितः अस्ति तदा राजकुमारी पृच्छति ओ पण्डितः स्वागतम् अस्माकं राजभवनं प्रति राज्यं प्रति स्वागतम् अनन्तरं राजकुमारः वदन्ति राजकुमारी भवती किमपि प्रश्नं पृच्छतु एषः महान् विद्वान् अस्ति अहं प्रश्नं पृच्छामि अस्तु अनन्तरं राजकुमारी उपविष्टवती अन्य आसनमस्ति उपविशति अनन्तरं राजकुमारः वदन्ति राजकुमारी अद्य पण्डितस्य मौनव्रतमस्ति भवती प्रश्नं पृच्छतु चर्चां करोतु राजकुमारी चिन्तयति चिन्ता नास्ति सः पण्डितः अस्ति अहं चर्चां करोमि सः पण्डितः अस्ति किल अस्तः राजकुमारी उपविष्टवती उपविशति तस्य पुरतः सः कपटपण्डितः अपि उपविष्टः राजकुमारी एवं पश्यति सः कपटपण्डितः अपि एवं पश्यति अनन्तरं राजकुमारी एकाम् अङ्गुलीं दर्शितवती तदा कपटपण्डितः पश्यति अङ्गुलीद्वयं प्रदर्शितवान् तदा राजकुमारी एवं पश्यति तिस्रः अङ्गुलीः प्रदर्शितवती सोऽपि सः किं कृतवान् अङ्गुलिचतुष्टयं प्रदर्शितवान् अनन्तरं राजकुमारी किं कृतवती 5 अङ्गुलीः अङ्गुलीः प्रदर्शितवती 5 अङ्गुलीः प्रदर्शितवती तदा सः एवं दृष्टवान् मुष्टिं प्रदर्शितवान् राजकुमारी उत्थितवती साक्षात् नमस्कृतवती भवान् महान् पण्डितः अस्ति भवान् मम पतिः भवतु भवान् योग्यः अस्ति अनन्तरं तस्मिन् क्षणे तत्र महाराजः तस्य पिता तत्र अस्ति पिताश्री एषः योग्यः अस्ति अहम् अनेन साकमेव विवाहं करोमि इति उक्तवती तदा महाराजस्य सन्तोषः कारण एषा पुत्री बुद्धिमती अस्ति विवाहमेव कर्तुं न इच्छति विवाहं कर्तुम् इच्छति परन्तु योग्यः वरः न प्राप्तः इदानीं सा एव वदति अहं तेन साकं विवाहं करोमि इति कदाचित् पुनः मनपरिवर्तनं भवति वा इति विचिन्त्य तस्मिन् क्षणेव महाराज आहूतवान् अर्चकः पुरोहितः आगच्छतु पुष्पमाला आनयतु तस्मिन् क्षणे आनयतु कारण राजकुमार्याः मनपरिवर्तनं भवति चेत् तस्मिन् क्षणे मालाम् आनयति अत्र मङ्गलविश्वामे महाङ्गलिं करोति अनन्तरं इति राजकुमारः विवाहः अभवत् राजकुमारः चिन्तयन्ति किम् एतत् अङ्गुलिद्वयं 3 4 5 मुष्टि पादस्वरं विवाहः ते चिन्तयन्ति अनन्तरं ते गत्वा राजकुमारी समीपं गच्छन्ति राजकुमारी भवती बहु ग्रेट् भवती बहु बुद्धिमती अस्ति वयं न जानीमः किम् अस्ति तदा राजकुमारी उक्तवती मम पतिः बुद्धिमान् अस्ति भवत्याः पतिः बुद्धिमान् अस्ति वयं जानीमः परन्तु एतत् किम् अर्थः कः तदा राजकुमारी उक्तवती सा पण्डितः अस्ति अतः तेन सम्भाषणस्य आवश्यकता नास्ति एव अहं किम् उक्तवती किं दर्शितवती एकाम् अङ्गुलीं दर्शितवती अर्थः कः भगवान् एकः एव तदा पण्डितः किम् उक्तवान् अङ्गुलिद्वयं दर्शितवान् इत्युक्ते किम् एकः एव परन्तु परमात्मा अस्ति जीवात्मा अस्ति परमात्मा जीवात्मा एकः परन्तु परमात्मा जीवात्मा द्वयम् अस्ति तदा राजकुमारी किं प्रदर्शितवती अर्थः कः जीवात्मा परमात्मा भवतु भगवतः कार्यं किमस्ति 3 कार्याणि सृष्टि संरक्षण संहार ब्रह्म सृष्टिं करोति संरक्षणं करोति संहार सो भगवान् इत्युक्ते तस्य 3 कार्याणि सन्ति कपटपण्डितः मम पतिः पण्डितः किं दर्शितवान् अङ्गुलिचतुष्टयं दर्शितवान् अर्थः कः एतत् सर्वम् अस्ति परन्तु एतत् सर्वं कुत्र अस्ति 4 वेदेषु ऋग्वेद यजुर्वेद सामवेद तेषु वेदेषु एव एते विषयाः सन्ति सृष्टि संरक्षण एतत् सर्वं कुत्र मूलं वेदाः इति 4 वेदाः तदा राजकुमारी अहं किं प्रदर्शितवती पञ्च अर्थः कः किमपि भवतु तत् पञ्चभूतं पञ्च पृथ्वी आप तेज वायु आकाश तदेव अस्ति
तदा पण्डितः किं प्रदर्शितवान् पुष्टि इत्युक्ते पृथ्वी आपो तेजो वायु आकाश एवं सर्वम् अस्ति चेदपि तत् सर्वं मिलित्वा आगच्छति चेदेव सृष्टिः भवति पृथ्वी एकम् आप एवं सर्वम् एकत्रीभवति तदनन्तरमेव सृष्टिः भवति अतः साधारणपुरुषाः तद् वक्तुं ज्ञातुं न शक्नुवन्ति साधारणपुरुषाः वक्तुं ज्ञातुं न शक्नुवन्ति एषः महान् पण्डितः अस्ति अतः सः एव सः मुक्तिं प्रदर्शितवान् अतः अहं ज्ञातवती सः महान् पण्डितः अस्ति तस्य पादस्पर्शं कृतवती इदानीं मम पतिः अस्ति मम महान् सन्तोषः अस्ति इदानीं सः कपटपण्डितः कः अस्ति जामाता राजजामाता महाराजस्य जामाता पुत्र्याः पति दशरथस्य जनकस्य पुत्री सीता सीतायाः पतिः श्रीरामः सो जनकस्य जामाता श्रीरामः सो महाराजस्य जामाता अस्ति रायल् जामाता अस्ति सः कुत्र अस्ति सः पाकशालां गतवान् आसीत् पाकशालां गत्वा एवम् उपविश्य रसगुल्ला गुलाब जामुन् रसमलाई सर्वं खादन् आसीत् तदा एते गतवन्तः पण्डित किम् एतत् किम् सा तस्य किञ्चित् उद्गीर्णमागतम् अनन्तरं सः पृष्टवान् तदा ते पृष्टवन्तः भवान् राजकुमारी एक अङ्गुलीं दर्शितवती अङ्गुलिद्वयं 3 4 5 मुष्टि पादस्पर्शं विवाहः किम् एतत् कारणं किम् अस्ति तदा तस्य अर्थः कः तदा सः जामाता कपटपण्डितः किञ्चित् रसगोलसं अनन्तरम् उक्तवान् सा बालिका मूर्खा बालिका महाराजस्य पुत्री स्यात् किमपि अस्ति मां दृष्ट्वा वदति एकाम् अङ्गुलीं दर्शयति अर्थः कः एकवारं मां ताडयति मां ताडयति वा एकवारं भवती ताडयति वा द्विवारं ताडयति तदा राजकुमारी किं कृतवती अङ्गुलित्रयं दर्शयति त्रिवारं सा ताडयति तदा अहं किम् उक्तवान् त्रिवारं भवति यदि भवती त्रिवारं ताडयति तर्हि अहं 4 वारं ताडयामि तदा सा राजकुमारी अहङ्कारिणी सा किं कृतवती किम् उक्तवती 5 वारं ताडयति तदा मम कोपः आगतम् बालिका अहं पुरुषः तादृशं पुरुषं दृष्ट्वा 5 वारं अहङ्कारिणी दुष्टे मूर्खे अहं किम् उक्तवती कृतवान् अहं मम मुष्टिं प्रदर्शयामि एकमुष्टिप्रहारेण मम गात्रं मुष्टिं प्रदर्शितवान् सा राजकुमारी भीता इदानीं चिन्ता नास्ति मम पत्नी एव इदानीं अहं सर्वं पश्यामि तदा ते अनन्तरं ते राजकुमारः गतवन्तः तस्मिन् दिने रात्रौ राजकुमार्याः प्रकोष्ठं प्रति एषः गतवान् अर्धक्षणे एव राजकुमारी ज्ञातवती अरे रे रे तस्याः पति सामान्यपुरुषः नास्ति मूर्खः अस्ति सामान्यमूर्खः अपि नास्ति सा चिन्तितवती अरे रे विश्वासवञ्चना जाता अहं किं वा करोमि करोमि अनन्तरं सा उक्तवती ए गच्छतु कुत्र गच्छामि गच्छतु रात्रिसमये अन्धकारे गच्छतु अहं द्रष्टुं न इच्छामि कारणं सा राजकुमार्याः गृहं राजकुमार्याः तस्याः पितुः राज्यम् अतः सा एव बासिनी सर्वत्र अतः समग्रराज्यं तस्याः अस्ति अतः सा उक्तवती गच्छतु सा गतवान् रात्रिसमये अन्धकारे दूरं गच्छति तत्र एकं भवनम् अस्ति सा भवनं गत्वा तत्र एकं भवनं पतितं रात्रिसमये तत्र गत्वा सम्यक् निद्रां करोति गोलिकां कृत्वा सम्यक् निद्रां करोति तस्मिन् समये रात्रिसमये तत्र एका महिला आगच्छति जिह्वा आगच्छति सा पश्यति तत्र कः शयनं करोति सा पृच्छति सा एषः पृष्टवान् कः तदा सा पृच्छति भवान् कः भवती का अहं काळी अस्मि एतत् मम मन्दिरम्
ओहो लाङ्ग् टैम् नो सी बहु कालतः न दृष्टवती भवती एव काली अहं भवत्याः दासः एव अस्मि भवत्याः दासः तदा कालीदेवी प्रसन्ना जाता आशीर्वादं कृतवती अनन्तरं सः कपटपण्डितः महान् पण्डितः कालिदासः इति नाम प्रसिद्धः जातः इति कथा सः बहु विद्वान् अस्ति विद्वान् अभवत् अनन्तरं सः इदानीं बहु पूर्वं कपटपण्डितः मूर्खः परममूर्खः महामूर्खः परन्तु इदानीं तु महान् विद्वान् बहु बुद्धिमान् सः आगतवान् आगत्य तस्य गृहम् आगत्य शब्दं कृतवान् अनन्तरम् अन्तः राजकुमारी अस्ति कः अस्ति तदा सः उक्तवान् अहं भवत्याः पतिः अत्र अस्मि राजकुमारी किं चिन्तयति सः परममूर्खः अस्ति अतः सः द्वारं न उद्घाटयति सामान्यतः गृहं प्रति पतिः आगच्छति चेत् पत्नी आगत्य द्वारम् उद्घाटयति स्वागतं करोति सामान्यमर्यादा परन्तु एषा पत्नी द्वारमेव न उद्घाटयति अस्ति कश्चित् वा विशेषः What's up, dude? इति अर्थः अस्ति कश्चित् वाग्विशेषः इति वदति द्वारं न उद्घाटयति तदा सः उक्तवान् ओहो एषा चिन्तयति अहं मूर्खः अस्मि सा किम् उक्तवती अस्ति कश्चित् वाग्विशेषः इति उक्तवती वा अहं दर्शयामि अन्तः सः गतवान् प्रथमपदम् अस्ति अस्ति उपयुज्य एकं काव्यं लिखितवान् अस्ति उत्तरस्यां देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरत्वयनिधिम् अवगाह्य स्थितः पृथिव्या इव मानदण्डः इति कुमारसम्भवस्य प्रथमः श्लोकः प्रथमश्लोकः अस्ति उत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः अर्थः कः कुमारसम्भवस्य प्रथमश्लोके वदति कालिदासः विवरणं करोति अस्ति उत्तरस्यां दिशि उत्तरदिश्याम् उत्तरस्यां दिशि देवतात्मा हिमालयो नाम नग इत्युक्ते किं न गच्छति नग पर्वतः गच्छति वा न सो न गच्छति नगाधिराजः हिमालयो नाम पर्वतराजा सः किं करोति पूर्व तोयनिधि इत्युक्ते समुद्रं अवगाह्य स्थितः पृथिव्या इव मानदण्डः सो भारतदेशस्य उत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिः पर्वतराजा स हस्तद्वयम् अवगाह्य कुत्र तोयनिधि टु द ओशन् ओके स्थितः पृथिव्या इव मानदण्डः इत्युक्ते मेशरिङ्ग् राड् सो इट्स् अ पोयिटिकल् वे आफ् डिस्क्रैबिङ्ग् द जोग्रफिकल् इण्डिया जोग्रफि इण्डिया एव अस्ति तस्य उत्तरभागे as a measuring rod मानदण्डः इव हिमालये तिष्ठति with both arms stretched to the sea so the concept of India भारतदेशः आर्यवर्तदेशः कालिदासस्य काले आसीत् कालिदासस्य काले कदा बहु अस्ति many years ago tell before 1947 अनन्तरम् तदा अयं श्लोकः बहु प्रधानश्लोकः कारणं किम् इत्युक्ते तस्मिन् काले कालिदासस्य काले कालिदासः as a poet describes the geographical extent of India, Himalaya to the sea, both arms stretched. अनन्तरम् अत्र केचन विद्वांसः महापण्डिताः सन्ति ते वदन्ति idea of India is a union of किमेकं मिस्टर् पप्पु महोदय इति कश्चित् वदति it's a union of bodies, union of organ body इति वक्तुं शक्यते भिन्नविषयः सो तदा आरभ्य भारतदेशः इत्युक्ते हिमालयतः कन्याकुमारी पर्यन्तं स्थितः पृथिव्या इव अस्ति उत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराज पूर्वापरस्तोयनिधिः अवगाह्य स्थितः पृथिव्या इव नागदण्डः सो राजकुमारी किम् उक्तवती अस्ति कश्चित् वाग्विशेषः प्रथमम् अस्ति उपयुज्य कुमारस्वामी लिखितवान् काव्यम् अनन्तरं कश्चित् कान्ता विरहगुरुणा स्वाधिकारात् प्रमत्तः शापेन स्तङ्गमितमहिमा वर्षभोगेन भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छायादर्शो वसति रामगिरि आश्रमेषु मेघदूतम् अथवा मेघसन्देशः इति एकं काव्यमस्ति बहु रमणीयकाव्यमस्ति कथा तस्य मेघसन्देशस्य कथा का इत्युक्ते एकः यक्षः कुबेरस्य असिस्टेण्ट् अस्ति तस्य दायित्वं कुबेरः किमपि कुपितः
कुबेरः कुपितः अतः कुबेरः शापं करोति कारणं कथा अस्ति अनन्तरं यक्षः तस्य किं निष्कासनं भवति तदा यक्षः ओ कुबेर कुबेर कृपया मास्तु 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 अहं गन्तुं न भवान् गच्छतु न अहं गच्छतु अनन्तरं सः गतवान् अनन्तरं रामटेक् इति वदन्ति नाग्पूर् समीपे एकः पर्वतः अस्ति तत्र एव सः स्थितवान् रामटेक् समीपे तत्र स्थित्वा सः एकवर्षम् एक्सैट् वनवास इव अनन्तरं सः तत्र तस्मिन् काले इन्स्टाग्राम् नासीत् वाट्सप् नास्ति ईमेल् नास्ति स्मार्ट् फोन् नासीत् सामान्य ट्रङ्क् काल् फोन् तत् पूर्वं ट्रङ्क् काल् अपि नासीत् तस्मिन् काले बहु कालमस्ति अनन्तरं सदा सर्वदा सः पत्न्याः विषये चिन्तयति स्म मम पत्नी तत्र अस्ति हा हा पत्नी तत्र चिन्तयति तदेव चिन्तयन् आसीत् तस्मिन् समये मेघाः आगच्छन्ति तद् मेघं दृष्ट्वा हे मेघं दृष्ट्वा सः मेघस्य दूतरूपं वदति मेघं वदति रे तत्र भवान् गच्छतु सः GPS अस्ति go straight turn to the right and you have reached the destination तदा एवमस्ति मेघं वदति भवान् एवं गच्छतु एवं गत्वा एवं गच्छतु तत्र उज्जयिनी नदी अस्ति उज्जयिनी नगरमस्ति तत्र क्षिप्रा नदी अस्ति क्षिप्रा नदी बहु कृशा भवति कारणं भवतः दर्शनेन सा क्षिप्रा नदी बहु स्थूला भवति इत्युक्ते समर् टैम् भवति तस्मिन् समये तदा ग्रीष्मकालः भवति मेघः आगच्छति वृष्टिः भवति वृष्टिः भवति क्षिप्रा नदी दुर्बला भवति भवतः आगमनं स्थूला भवति एवमेव मम पत्नी अपि पुनः अहं साक्षात्करितुं सो रामटेक्तः हिमालयपर्यन्तं डैरेक्षन् GPS वदति अनन्तरं यु हव् रीच्ड् द डेस्टिनेशन् गमनानन्तरं तत्र भवान् गच्छतु मम पत्नी रोदनं कृत्वा तिष्ठति कदाचित् तस्याः अङ्गुलीयकं कङ्कणं भवति तस्य अङ्गुलीयकं कङ्कणं भवति कारणम् अतीव कृशा जाता सा अतीव दुःखेन मम पतिः कुत्र अतः तस्य अङ्गुलीयकं कङ्कणं भवति तावत् कृशा भवति अतः तस्य डिस्टर्ब् न करोतु मन्दं गत्वा एवं वदतु इति वदति तद् बहु रमणीयकथा अस्ति रमणीयपद्यमस्ति मेघदूतम् अथवा मेघसन्देशः सो अस्ति कश्चित् इति उपयुज्य काव्यद्वयं कुमारसम्भवं तृतीयं किमासीत् वागर्थाविव सम्पृक्तौ वागर्थप्रतिपते जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति किमस्ति रघुवंशस्य प्रथमः श्लोकः अस्ति वागर्थाविव सम्पृक्तौ तद् वागर्थः रघुवंशस्य श्रीरामस्य इक्ष्वाकुवंशस्य श्रीरामस्य पिता दशरथः आजा दिलीप तेषां रघुवंश सूर्यवंशस्य कथा अस्ति पद्यमस्ति अतः त्रीणि काव्यानि लिखितवान् किं काव्यं रघुवंश इति त्रीणि काव्यानि लिखितवान् राजकुमार्याः वाक्यं किमासीत् अस्ति कश्चित् वाक् विशेषः इति उपयुज्य सः लिखितवान् अनन्तरं सः बहु प्रसिद्धः महाकवि कालिदासः इति प्रसिद्धः जातः इति कथा ज्ञातवन्तः किल सन्तोषः अस्ति वा मम बालमोदिनी कथा